यत्पादकञ्ज रजसा परिभूषिताङ्गा। यत्पादपद्म मधुपायित मानसा ये। यत्पादकञ्ज रजसा परिभूषिताङ्गा। यत्पादपद्म मधुपायित मानसा ये। यत्पादकञ्ज रजसा परिभूषिताङ्गा। यत्पादपद्म मधुपायितमानसा ये। यत्पादकञ्ज रजसा परिभूषिताङ्गा। यत्पादपद्म मधुपायितमानसा ये। यत्पादपद्म परिकीर्तन जीर्णवाचः। यत्पादपद्म परिकीर्तन जीर्णवाचः। यत्पादपद्म परिकीर्तन जीर्णवाचः स्तद्धर्शनं दुरितकानन दावभूतं। स्तद्दर्शनं दुरितकानन दावभूतं। स्तद्दर्शनं दुरितकानन दावभूतं। यत्पादकञ्ज रजसा परिभूषिताङ्गा। यत्पादपद्म मधुपायित मानसा ये। यत्पादपद्म परिकीर्तन जीर्णवाचः स्तद्दर्शनं दुरितकानन दावभूतं। यत्पादकञ्ज रजसा परिभूषिताङ्गा। यत्पादपद्म मधुपायित मानसा ये। यत्पादपद्म परिकीर्तन जीर्णवाचः स्तद्दर्शनं दुरितकानन दावभूतं। यत्पादकञ्ज रजसा परिभूषिताङ्गा। यत्पादपद्म मधुपायित मानसा ये। यत्पादपद्म परिकीर्तन जीर्णवाचः स्तद्दर्शनं ದುರಿತಕಾನನ ದಾವಭೂತಂ. ಸೊ ಇಲ್ಲಿವರೆಗೂ ಪ್ರಾಕ್ಟೀಸ್ ಮಾಡಾದಮೇಲೆ, ನನ್ನ ವೀಡಿಯೋಗಳನ್ನು ನೋಡ್ಕೊಂಡು ಪ್ರಾಕ್ಟೀಸ್ ಮಾಡಾದಮೇಲೆ ದಯವಿಟ್ಟು ಕಮೆಂಟ್ ಸೆಕ್ಷನ್ನಲ್ಲಿ ಇಷ್ಟನ್ನು ಪ್ರಾಕ್ಟೀಸ್ ಮಾಡಿದ್ದೀನಿ, ಮುಂದಿನ ಶ್ಲೋಕವನ್ನು ಅಪ್ಲೋಡ್ ಮಾಡಿ ಎಂದು ತಿಳಿಸಿದರೆ ನಾನು ಮುಂದಿನ ಶ್ಲೋಕಗಳನ್ನು ಅಪ್ಲೋಡ್ ಮಾಡ್ತೇನೆ. ಸೊ ಹಿಂದಿನ ಶ್ಲೋಕವನ್ನು ಒಂದ್ಸರಿ ರಿವೈಸ್ ಮಾಡಿಬಿಟ್ಟು ಇದನ್ನು ಒಂದ್ಸರಿ ರಿವೈಸ್ ಮಾಡೋಣ. ಯತ್ಪಾದೋದಕ ಸಂಚಯ ಸುರನದೀ ಮುಖ್ಯಾಪಗಾಸಾದಿತಾ ಸಂಖ್ಯಾನುತ್ತಮಪುಣ್ಯಸಂಘ ವಿಲಸತ್ ಪ್ರಖ್ಯಾತಪುಣ್ಯಾವಹಃ ದುಸ್ತಾಪತ್ರಯನಾಶನೋ ಭುವಿ ಮಹಾ ವಂಧ್ಯಾಸುಪುತ್ರಪ್ರದೋ ವ್ಯಂಗಸ್ವಂಗಸಮೃದ್ಧಿದೋ ಗ್ರಹಮಃ ಪಾಪಾಪಹಸ್తం ಶ್ರಯೇ.